श्रीगणेशशारदागुरुभ्यो नमः। शुक्लाम्भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। शारदा शारदाम्भोजा वदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात्। भारती करुणापात्रं भारती पदभूषणं भारती पदमारूढं भारती तीर्थमाश्रये। विद्याविनयसम्पन्नं वीतरागं विवेकिनं वन्दे वेदान्ततत्त्वज्ञं विदुशेखरभारतीम्। ॐ श्रीललिताम्बिकायै नमः। श्रीशङ्करभगवत्पादकृता गुरुब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीमन्महागणाधिपतये नमः। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। शङ्कारूपेण मच्चित्तं पङ्कीकृतमबुद्ध्यया किङ्करीयस्य सामाया शङ्कराचार्यमाश्रये। सौन्दर्यलहरी शिवशक्तायुक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि। अतः स्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्याः प्रभवति। तणीयां सम्पातुं तव चरणपङ्केरुहभवं विरिञ्चित् सञ्चिन्वन् विरचयति लोकानविकलं। वहत्येनं शौरिः कथमपि सहस्रेण शिरसां हरस् संशुद्ध्येनं भजति भसितोद्धूलनविधिम्। अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्दस्तुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानं दंष्ट्रा मुररिपुवराहस्य भवति। त्वदन्यः पाणिभ्यामभयवरदो दैवतगणस्त्वमेका नैवासि प्रकटितवराभित्यभिनया। भयात्त्रातुं दातुं फलमपि च वाञ्छत्समधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ। हरिस्वामाराध्या प्रणतजनसौभाग्यजननी पुरा नारी भूत्वा पुररिपुमपि क्षोभमनयत्। स्मरोऽपि त्वां नत्वा रतिनयनलेह्येन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महताम्। तनुः पौष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायो धनरतः। तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपामपाङ्गन्ते लब्ध्वा जगदिदमनङ्घो विजयते। त्वनत्काञ्चीधाम खरिकलभकुम्भस्तननतापरीक्षीणामध्ये परिणतचरच्चन्द्रवदना। धनुर्बाणान् पाशं शृणिमपि ददाना करतलैः पुरस्तादास्तां नः पुरमतितुराहो पुरुषिका। सुधा सिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपो भवनवति चिन्तामणिगृहे। शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्यः कतिचन चिदानन्दलहरीं। महीमूलाधारे कमपि मणिपूरे हुतवहं स्थितं
स्वादिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथं सहस्रारे पद्मे सह रहसि भक्त्या विहरसे सुधाधारासारैश्चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसं नायमहसः अवाप्य स्वां भूमिं भुजगनिभमज्जुष्टवलयं स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणि चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिर्नाभिर्शम्भोर्नवभिरपि मूला प्रकृतिभिः चतुष्चत्वारिंशद्वसुजलकलात्रिवलयाद्रिरेकाभिः सार्धं तव चरणकोणाः परिणतः स्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्रः कल्पन्ते कथमपि विरिञ्चित् प्रभृतयः यदा लोकौत्सुक्यादमरललना यान्ति मनसा तपोभिर्दुष्पापामपि गिरिशसायुज्य पदवीं नरं वर्षीयां तं नयनविरसं नर्मसुचरं तवापाङ्गान् लोके पतितमनुधावन्ति शतशः गलद्वेणीबन्धाः कुचकलशवित्रस्तसिचयाः हठत्रुट्यत्काञ्च्यो विगलितधुकूला युवतयः क्षितौ षट्पञ्चाशद्भिः समधिकपञ्चाशदुदके हुताशे द्वाषष्टिश्चतुरधिकपञ्चाशदनिले दिवि द्विषट्त्रिंशन्मनसि च चतुष्षष्टिरिति ये मयूखास्तेषामप्युपरि तव पादाम्बुजयुगं शरज्योत्स्नाशुद्धां शशियुतजटाजूटमकुटाम्बरत्रासत्रानस्फटिकघुटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निधदते मधुक्षीरद्राक्ष मधुरिमधुरीनः वनितयः करीन्द्राणां चेतः कमलवनभालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवतीं विरिञ्चित् प्रेयस्यस्तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिर्विदधति सतां रञ्जनममी सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिर्वशिन्यात्याभिः स्वां सहजननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गरुचिभिर्वचोर्भिर्वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणि श्रीसरणिभिर्दिवं सर्वामुर्वी मरुनिमनिमग्नां स्मरति यः भवन्त्यस्यत्र स्यत्वनहरिणशालीननयनाः सहुर्वश्या कति न गिर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगमदस्तस्य तदतो हरार्थं ध्यायेत्यो हरमहिषिते मन्मथकलां स सत्यः संक्षोभं नयति वनिता इत्यदिलघु त्रिलोकीमप्याशुभ्रमयति रविन्दुस्तनयुगां किरन्ति मङ्गेभ्यः किरणनिकुरुम्भामृतरसं हृदित्वा मादत्ते हिमकरशिलामूर्तिमिव यः ससर्पानं दर्पं शमयति शकुन्तादिभयिवाज्वराप्लुष्टान् दृष्ट्या सुखयति सुधाधारसिरया तटिल्लेका तन्वीं तपनशिशिवैश्वानरमयीं निषण्णां षण्णामप्युपरि कमलानां तव कलां महापद्माटव्यं हृदितमलमायेन मनसा महन्तः पश्यन्तो ददति परमाह्लादलहरीं भवानि त्वं दासे मयि वितरदृष्टिस्तकरुणास्थितीति स्तोतुं वाञ्छान् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्यपदवीं मुकुन्दः ब्रह्मेन्द्रस्फुटमकुटनीराजितपदां त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्थं शम्भोरपरमपि शङ्के हृतमभूत् तदेव त्वत्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्भ्रं
कुटिलशशिचूडालमकुटं जगत्सूते धाता हरिरवति रुद्राः क्षपयते तिरस्कुर्वन्नेतत्स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवः स्तवाज्ञामाल्यम्भा क्षीणचलितयोर्भूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता ये ते शश्वन् मुकुलितकरोत्थं तमकुटः विरिञ्चित् पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनधो याति निधनं वितन्द्री माहेन्द्री विततिरपि सम्मीलितदृशामः संहारेऽस्मिन् विहरति सति त्वत्पतिरसौ झपो झल्पा शिल्पं सकलमपि मुद्रा विरचना गतिः प्रादक्षिण्याक्रमणमशनाद्या हृतिविधिः प्रणामस्संवेशः सुखमखिलमात्मार्पणदृशा पर्यायास्तव भवतु यन्मे विलसितं सुधामप्यस्वाद्या प्रतिभयजरा मृत्युहरिणीं विपद्यन्ते विश्ये विदिशतमकमुखाद्यादिविशदः करालं यक्ष्वेलं कबलितवतः कालकलना न शम्भोस्तन्मूलं तव जननि ताटङ्कमहिमा किरीटं वैरिञ्चं परिहरपुरः कैटभभिदः कटोरे कोटीरे स्खलसि जहि जम्भारिमकुटं प्रनम्रेष्वेतेषु प्रसभमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते पदेहोत्पूताभिर्गृणिभिरनिमाद्याभिरभितो निषव्य नित्ये त्वामहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयनसमृद्धिं तृणयतो महा संवर्ताग्निर्विरचयति नीराजनविधिं चेतोश्चेष्ट्या तन्त्रे सकलमतिसन्धाय भुवनं स्थितस्तत्सिद्धि प्रसवपरतन्त्रैः पशुपतिः पुनस्वन्निर्बन्धादखिलपुरुषार्थैकघटना स्वतन्त्रे तन्त्रं क्षितितलमवातीतरदिदं शिवाशक्तिः कामः क्षितिरतरभिषीतकिरणा स्मरोऽहं सचक्रास् तदनु च परामारहरयः अमीहृल्लेखाभिस्त्रिसृभिरवसानेषु घटिता भजन्ते वर्णास्ते तव जननि नामावयवतां स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनोर्निधा एके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्षमलया शिवाग्नौ जुह्वन्ताश्रु सुरभिघृतधाराहृतिशतैः शरीरं त्वं शम्भो शशिमिहिरवक्षोरुहयुगं तवात् मानं मन्ये भगवति नवात्मानमनघम् हताशेषस्येषि जयमुभयसाधारणतया स्थितः सम्बन्धो वां समरसपरानन्द परयोः मनस्त्वं व्योमत्वं मरुदसि मरुस्तारतिरसित्वं
स्वमास्त्वं भूमिस्त्वयि परिणतायां न हि परं त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवतिभावेन बिभृशे तवाज्ञाचक्रस्थं तपनशिशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यन् भक्त्या रविशशिशुचीनामविषये निरालोके लोके निवसति हि भालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकं शिवं सेवे देवीमपि शिवसमाना व्यवसिताम् ययोः कान्त्या यान्त्या शशिकिरणसारूप्यसरणेर्विधूतन्तर्ध्वान्ता विलसति चकोरीव जगति समुन्मीलसंवित्कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापादष्टादशगुणितविद्या परिणतिः यदा दत्ते दोषात् गुणमखिलमद्भ्यापय इव तव स्वादिष्टाने हृतवहमधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं तां च समयां यदा लोके लोकान् दहति महति क्रोधकलिते दयार्दाया दृष्टिर्शिशिरमुपचारं रचयति तटिं त्वन्तं शैत्या धिमिरपरिपन्तिस्फुरणया स्फुरन्नाना रत्नाभरण परिणान्द्रेन्द्रधनुषं तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम् तवाधारे मूले सहसमयाय लास्यपरया नवात्मानं मन्ये नवरसमहत्ताण्डवनटम् उभाभ्यायेताभ्यामुदयविधिमुद्दिश्य दययासना ताभ्यं जङ्गे जनकजननीमज्जिगधितं गतैर्माणिक्यत्वं गगनमणिभिस्सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्छायाच्छूरनशबलं चन्द्रशकलं धनुर्शौनशीरं किमिति न निबध्नाति दिशनाम् धुनोतु ध्वान्तं नास्तुलितदलितेन्द्रीवरवरं गणस्निग्धं श्लक्ष्यं चिकुरनिकुरुम्भं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन् तस्मिन् मन्ये बलमथनवाटीभितपिनां तनोतु क्षेमं नास्तव वदनसौन्दर्यलहरी परिवाहस्रोत्रस्सरनिधिवसीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरी भारतिमिराद्विषां वृन्दैर्बन्धीकृतमिव नवीनार्ककिरणम् अराळे स्वाभाव्याधरिकलभश्रीविरलकैः परितं ते वक्त्रं परिहसति पङ्केरुहरुचिं दरस्मेरे यस्मिन् दशनरुचिकिञ्जल्करुचिरे सुगान्धौ माद्यां तीर्स्मरदहनचक्षुर्मधुलिहः ललाटं लावण्याद्युतिविमलमाभाति तव यद्वितीयं
तन्मन्ये मकुटघटितं चन्द्रशकलं विपर्यासन्न्यासादुभयमपि सम्भूय च मितः सुधा लेपस्योतिः परिणमतिराकाहिमकरः भ्रुवौ कुग्ने किञ्चित् पवनभयभङ्गव्यसनिनी त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणं धनुर्मन्ये सव्येतरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे अहस्तूते सव्यं तयनयनमर्कात्मकतया द्रिया मां वामं ते सृजति रजनीनायकतया तृतीया ते दृष्टिर्दलदलितहेमात्कुचरुचिः समाधत्ते सन्ध्या दिवसनिशयोरन्तरचरी विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयैः कृपाधाराधार किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगरविस्तारविजया ध्रुवं तत्तन्नाम व्यवहरणयोग्या विजयते कवीनां सन्दर्भस्तबकमकरन्धे करसिकं कटाक्ष व्याक्षेपा भ्रमरकलभौ कर्णयुगलम् अमुञ्चौन्तौ दृष्ट्वा तव नवरसास्वादतरलौ असूया संसर्गाधलिकनयनं किञ्चिदरुणम् शिवे शृङ्गारार्था तदितरजने कुस्तनपरा सरोषा गङ्गायां गिरिशचरिते विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्यजननी सखीषु स्मेराते मयि जननि दृष्टिः सकरुणा गते कर्णाभ्यर्णं गरुत इव पक्ष्मानि ददति पुरां जेतुश्चेत्रा प्रश्रमरसविद्रा वनफले इमे नेत्रे गोत्राधरपतिकुलोत्थं सकलिके तवा कर्णाकृष्ट स्मरशिरविलासं कलयतः विभक्तत्रैवर्ण्यं व्यतिकरितलीलाञ्जनतयाभिभाति त्वन्नेत्रत्रितयमिदमीशानधयिते पुनः स्पष्टुं देवान् द्रुहिणहरिरुद्रानुपरतान् रजःसत्त्वं बिभ्रत्तम इति गुणानां त्रयमिव पवित्रीकर्तुं नहुः पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैररुणधवलश्यामरुचिभिः दनशोनो गङ्गातपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि सम्भेदमनघं निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहुः सन्तो धरणिधरराजन्यतनये त्वदुन्मेषच्छातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्खे परिहृतनिमेषास्तव दृशः तवेपन्ने कर्णे जपनयनपैशून्यचकितानिली यान्ते तोये नियतमनिमेषस्य परिकाः इयञ्चस्सिर्बन्धच्छदपुटकवाटं कुवलयं जहाति प्रत्यूषे विनिशितविघटय्यत्प्रविशति दृशाद्राग्रीयस्याधरदलितनीलोत्पलरुचादवीयां सन्धीनं कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिर्यतावने वा हर्मे वा समकरनिपातो हिमकरः अरालं ते पाणियुगलमकराजन्यतनयेन केशा माधत्ते कुसुमशरकोदण्डकुतुकं तिरच्छीनो यत्र श्रवणपथमुल्लङ्घ्य विलसन्नपङ्ग
व्यासङ्गो दिशति शिरसं ध्यानदिशनाम् स्फुरत्कण्डाभोगक् प्रतिफलितताडङ्कयुगलं चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं हेमारुह्यद्रोह्यत्यवनिरतमर्केन्दुचरणं महावीरो मारः प्रमथपतये सज्जितवते सरस्वत्या सूक्तिरमृतलहरी कौशलहरीः पिबन्त्यः शर्वाणि श्रवणचुलुकाभ्यामविरलं चमत्कारश्लाघाचलितशिरसा कुण्डलगणो गणत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते असौ नासावंशसुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितं वहत्यन्तर्मुक्ता शिशिरकरनिःश्वासगलितं समृद्धा यद्धासं बहिरपि स मुक्ता मणिधरः प्रकृत्या रक्तायस्तव सुदरिदन्ताच्च दरुचेः प्रवाक्ष्ये सादृश्यं जनयतु फलं पितृमलता न बिम्बं त्वद्बिम्बा प्रतिफलनरागाधरुणिमं तुलामाध्यारोढुं कथमिव न लज्जेत कलया स्मिता ज्योत्स्नाझालं तव वदनचन्द्रस्य बिभतां चकोरानामासि दतिरसतया चिञ्छुझडिमा हतस्ते शीतांशोरमृतलहरीराम्लरुचयः पिबन्ति स्वच्छन्दं निशिनिशिभृशं काञ्जिकधिया अविश्रान्तुं प्रत्युर्गुणगणकथाम्रेडनजपा पुष्पच्छाय तव जननि जिह्वा जयति सा यदग्रासीनाय स्फटिकदृशदच्छाच्छभिमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा रणे चित्वा दैत्यानपहृतशिरत्रैः कवचभिर्निवृत्तैः चण्डांशा त्रिपुरहर निर्माल्यविमुखैः निःविशाकेन्द्रोपेन्द्रैः शशिविशदकर्पूरशकलाविलीयान्ते मातस्तव वदनताम्बूलकफलः विपञ्चा गायन्ते विविधमपधानं पुररिपोस्तया रक्ते वक्तुं चलितशिरसा साधुवचने स्वदीयैर्माधुर्यैरपलपिततन्त्रीकलरवां निजां वीणां वाणी निचुलयति चोलेन निभृतं कराग्रेण स्पृष्टं तुहिनगिरिनावस्तलतया गिरीशेनोदस्तं मुहुरधरपाणकुलतया कराग्राह्यं शम्भोर्मुखमुकुरवृन्तं गिरिसुते कथं कारं भ्रूमस्तव चुबुकमौपम्यरहितं भुजाश्लेषन्नित्यं पुरतमैथुं घण्टकवती तव ग्रीवाधत्ते मुखकमलनालश्रियमियं स्वता श्वेताकालगरुबहुलजम्भालमलिना मृणाली लालित्यं वहति यतदोहारलतिका गले रेकस्त्रीस्त्राङ्घतिगमक गीतैकनिपुणे विवाहव्यानद्धप्रगुण गुणसङ्ख्या प्रतिभुवः विराजान्ते नानाविधमधुररागाखरभुवां त्रयाणां ग्रामाणां स्थितिनियमसीमान इव ते मृणालीभृद्वीनां तव भुजलतानां चितसृणां चतुर्भिः सौन्दर्यं सरसिजभव सौथिवदनैः नखेभ्यः सन्त्रस्यन् प्रथममथनाथन्तकरिपो चतुर्णां शीर्षाणां सममभय
हस्तार्पणनकानामुद्योतैर्नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कथमु मे कयाचिद्वा साम्यं भजतु कलया हन्त कमलं यदि क्रीडल्लक्ष्मी चिर्नतललाक्षारसचनं समं देवि स्कन्धाद्विपवदनपीतं स्तनयुगं तवेदं नः खेदं हरतु सततं प्रस्नुतमुखं यथा लोक्या शङ्काकुलितहृदयो हासजनकस्वकुम्भौर्हेरम्बः परिमृशति हस्तेन झटिति अमूते वक्षोजावमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्धो न गभति पताके मनसि नः पिबन्तौ थौ यस्मादविधितवधूसङ्गरसिकं कुमारावद्यापिर्विरधवदन क्रौञ्चदलनौ वहात्यम्बस्तम्भेरमधनुजा कुम्भप्रकृतिभिः समारब्धं मुक्तामणिभिरमलां हारलतिकां कुशाभोगोभिम्बाधररुचिभिरन्तश्यवलितां प्रतापव्यामिश्रां पुरदमयितुं कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधरशन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव तयावत्या दत्तं धविडशिशुरास्वाद्य तव यत्कवीनां प्रौढानां भजनिकमनीयः कवयिता हरक्रोधज्वाला बलिभिरवलीडेन वपुषा गभीरे तेनाभिसरसि कृतसङ्गो मनसि जः समुत्तौ स्तौ तस्मादचलतनये धूमलतिका जनास्तां जानीते तव जननि रोमावलिरिति यदेतत्कालिन्धी तन्नुतरतरङ्गाकृतिशिवे कृशे मध्ये किञ्चिज्जननि तव यद्भाति सुधिया विमर्दादन्योन्यं कुशकलशयोरन्तरगतं तनुभूतं व्योमप्रविशदिव नाभिं कुहरिणीं स्थिरो गङ्गावर्तस्तनमुकुलरोमावलिलताकलावालं कुण्ठं कुसुमशरतेजो हृतभुजः रतिर्लीलागारं किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धेर्गिरिशनयनानं विजयते निसर्गाक्षीणस्य स्तनतटभरेण क्लमजुषो नमन्मूर्तेर्नारी तिलकशनकैस्तृट्यत इव चिरं ते मध्यस्य स्त्रुटिततटिनीतीरतरुणान् समावस्तस्तें नो भवतु कुशलं शैलतनये कुशौ सद्यस्विद्यत्तटघटितकूर्पासभिधुरौ कुशन्थौ दुर्मूले कनककलशाभौ कलयता तव त्रातुं भङ्गाधलमिति वलग्नं तनुभुवा त्रिदानद्धं ते त्रिवलिलवलीवल्लिभिरिव कुरु त्वं विस्तारं क्षितिधरपतिः पार्वतीनिजन्नितम्ब दाचिद्या त्वयिहरणरूपेण निदधे अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमतीं नितम्ब प्राग्भारस्थगयति लघुत्वं नयति च करीन्द्राणां चुण्डन् कनककदलीकाण्डपटलीमुभाभ्य मूरुभ्यामुभयमपि निर्जित्य भवति सुमृद्धाभ्यं प्रस्युः प्रणतिकठिनाभ्यां गिरिसुते विधिज्ञे जानुभ्यां विबुधकरिकुम्भद्वयमसि
पराधेतुं रुद्रं त्रिगुणशरगर्भौ गिरिसुते निषङ्गौ जिङ्घेते विषमविशिखो भाडमकृता यदग्रे दृश्यन्ते दशशरफलः पादयुगलेन काग्रन् चिद्मन्नः स्फुरमकुटचाणैकनिशिताः स्मृतीनां मूर्तानौ ददति तव यौशेखरतया मयमा पेतौ मातः शिरसि दयया देहि चरणौ ययोः पाद्यं पातः पशुपतिजटाजूटतटिनीययोर्लाक्षालक्ष्मीररुणहरिचूडामणिरुचिः नमो वाकं भ्रूमो नयनरमणीयाय पदयोस्तवास्मै द्वन्द्वाया स्फुटरुचिरसालक्तकवते असूया यत्यन्तं यदभिहननाय स्पृहयते पशूना मीशानः प्रमदवनकङ्केलितरमे मृषा कुत्वा गोत्रस्खलनमतवैलक्ष्यनमितं ललाटे भर्तारां चरणकमले ताडयति ते चिरादन्तशल्यं दहनकृतमुन्मूलितवता तुला कोटिक्वाणैः किलिकिलितमीशानरिपुना हिमानि हन्तव्यं हिमगिरिनिवासे कचतुरौडिशायां निद्राणां निशिचरमभागे च विशधौ वरं लक्ष्मीभातं श्रियमतिसृजन्तौ समयिनां सरोजं त्वत्पादौ जयनि जय तच्चित्रमिह किं पदं ते कीर्तिना प्रपदमपदं देवि विपदं कथं नीतं सद्भिः कठिनकमटीकर्परतुलां कथं वा फाणिभ्यामुपयमनकाले पुरभिदा यदा दायन्यस्तं दृशति दयमानेन मनसा नखैर्नाकस्त्रीणां करकमलसङ्कोचशशिभिस्तरूणां दिव्यानां हसत इव ते चण्डिचरणौ फलानि स्वस्तेभ्यः किसलयकराग्रेण ददतां दरिद्रेभ्यो भद्रं श्रियमनिशमह्नाय ददतौ दधाने दीनेभ्यः श्रियमनिशमाशानुसदृशी ममन्दं सौन्दर्यप्रकरमकरन्धं विकिरति तमास्मिन् मन्दारस्तबकसुभगे यातु चरणे निमज्जन् मज्जीवः करणचरणाषट्चरणतां पदन्यासक्रीडा परिचयमिवारब्धु मनसस्थलन् कन्ते केलं भवनकलहंसा न जहति अतस्तेषां शिक्षां सुभगमणिमञ्जीररनितच्छलादाचक्षानं चरणकमलं चारुचरिते गतास्ते मञ्चत्वं द्रुहिणहरिरुद्रेश्वरभृतः शिवास् स्वच्छच्छायकपटघटितप्रच्छादपटः त्वदीयानां भातं प्रतिफलनरागारुणतया शरीरी शृङ्गारो रस इव दृशं दौग्धिकुतुकम् अडालाकेशेषु प्रकृतसरला मन्दहसिते शिरी शाभाचित्ते दृशधुबलशोभाकुचतटे दृशं तन्वीमध्ये पृथुरुरसिजारोहविषये जगत्त्रातुं शम्भोर्जयति करुणा काचिधरुणा कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयं कलाभिः कर्पूरैर्मरकतकरण्डं निभिडितम् अतस्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विधिर्भूयो भूयो निभिडयति नूनं तव कृते पुरा रातेरन्तः पुरमसि त्वता स्वच्चरणयोः सपर्या
मर्यादा तरलकरणानामसुलभा तथा ह्येते नीता श्रितमकमुका सिद्धिमतुलां तव त्वारो पान्तस्थितिभिरनिमाध्याभिरमरः कलस्तं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्यः को वा न भवति पथिकैरपि धनैः महादेवं हित्वा तव सति सतीनामचरमे कुचाभ्य मा सङ्गः कुरवकतरोरप्यसुलभः गिरामाहुर्देवीं गृहिणीमागमविदो हरेः पत्नीं पद्मां हरसहचरीमद्रितनया तुरीया कापि त्वं दुरधिगमनिस्सीममहिमा महा माया विश्वं भ्रमयसि परब्रह्ममहिषी कदा काले मातः कथय कलिता रक्तकरसंपिबेयं विद्यार्थे तव चरणनिर्णेजनजलं प्रकृत्या मूकानामपि च कविताकारणतया कदा धत्ते वाणी मुखकमलताम्बूलरसताम् सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रतेः प्रातिव्रत्यं शिथिलयति रम्येन वपुषा चिरं जीवन्नेमाक्षिपितपशुपाशाव्यतिकरः परानन्दाभिक्यं रसयति रसं त्वद्वचनवान् प्रतीपज्वालाभिर्दिवसकरनीराजनविधिसुधा सूतिच्छन्द्रो फलजललवैरग्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणं त्वदीयाभिर्वाग्भिर्स्तव जननि वाचां स्तुतिरियम् इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ सौन्दर्यलहरी अपराधश्लोकमु अपराधसहस्राणि क्रियस्तेनाहर्निशं मया दासोऽयमिति मां मत्वा क्षेमस्व परमेश्वर यदक्षरपदभ्रष्टं मात्रहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु ते हर हर शम्भो गिरिजाबन्धो शिव शिव शङ्कर भूतपते गिरिजामहापज्वलते कस्मात् उत्तरदीनकृपाजलदे शङ्कर शिवा शम्भो महादेव शङ्कर शिवा।